श्रीरामरक्षास्तोत्रम्। ॐ अस्य श्रीरामरक्षास्तोत्रमन्त्रस्य बुधकौशिकऋषिः श्री सीतारामचन्द्रो रेवता अनुष्टुप्छन्दः सीताशक्तिः श्रीमान् हनुमान् कीलकम् श्रीरामचन्द्रप्रीत्यर्थे रामरक्षास्तोत्रजपे विनियोगः। ध्यायेदाजानुबाहुं धृतशरधनुषं पद्मपद्मासनस्थम् पीतं वासोपसानं नवलकमलदलस्पर्धिनेत्रं प्रसन्ना वामाङ्कारूढसीतामुखकमलविलल्लोचनं नीरदाभम् नानालङ्कारदीप्तं ददतमुरजटामण्डलं रामचन्द्रम्। ॐ चरितं रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरं पुंसां महापातकनाशनम् ध्यात्वा नीलोत्पलश्यामं रामं राजेवलोचनम् जानकी लक्ष्मणोपेतं जटामुकुटमण्डिताम् सासिकोणधनुर्बाणपाणिं नक्तं चरान्तकाम् स्वलीलया जगत्रातुरमाविर्भूतमजं विभो रामरक्षां भजेत् प्राज्ञः पापघ्ने सर्वकामदाम् शिरो मे राघवः पातो भालं दशरथात्मजः कौसल्येयो दृशो पातो विश्वामित्रप्रियः श्रुते घ्राणं पातु मकत्राता मुखं सौमित्रवत्सलः जौवां विद्यानिधि पातो कण्ठं भरतवन्दितः स्कन्दो दिव्यायुधः पातो भुजो भग्निर्शकामुकः करो सीतापते पातो हृदयं चामजज्ञजे मध्यं पातो खरध्वंसे नाभिं जाम्बवदाश्रयः सुग्रीवे सह कटीपातो शक्तिः हनुमत्प्रभुः ओरो रघुत्तमः पातो रक्षः कुलविनाशके जानुमीशेत्वकृतपातो जङ्गे दशमुखान्तकः पादो विभीषणश्रीदः पातो रामखिलं वपुः एतं रामबलोपेतां रक्षां यः सुकृते पठेत् सचिरायुः सुखी पुत्रे विजये विनये भवेत् पातालभूतलभ्योमाचारिणश्चद्मचारिणः न द्रष्टुमपि शक्तास्ते रक्षितं रामनामये रामेति रामभद्रेति रामचन्द्रेति वा स्मरान् नरो न लिप्यते पापैर्भुक्तिं मुक्तिं च विन्दते जगज्जयत्रैकमन्त्रेण रामनाम्ना विरक्षिताम् यः कण्ठे धारयेत् तस्य करस्थाः सर्वसिद्धयः वज्रपञ्जारनामेदं यो रामकवचं स्मरेत् अव्याहताज्ञः सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने राम रक्षामि मां हरः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः आरामः कल्पवृक्षाणां रामः सकलापदाम् अवे रामस्त्रिलोकानां रामः श्रीमंसनप्रभुः तरुणोरोपसम्पन्नो सुकुमारो महाबलो पुण्डरीकविशालाक्षो चीरकृष्णाजिनाम्बरो फलमूलासिनो दान्तो तामसो ब्रह्मचारिणो पुत्रौ दशरथस्तस्येतो धातरो रामलक्ष्मणौ शरण्यौ सर्वसत्त्वानां श्रेष्ठौ सर्वधनुष्मदां रक्षः कुलनिहन्तारो त्राये धाम्नो रघुत्तमो आत्तसज्जधनुषा विसुस्पृहा वक्षया सुगतिसङ्गसङ्गिनो रक्षणाय मम रामलक्ष्मणा वक्रतः पतिशदैव गच्छताम् सन्नद्धः कवचे खङ्गे चापबाणाधरो युवा गच्छन् मनोरथान्नश्च रामः पातो स लक्ष्मणः रामो दाशरथे शूरो लक्ष्मणानुचरो बले काकुत्स्थः पुरुषः पूर्णः कौसल्येयो रघुत्तमः वेदान्तवेद्यो यज्ञेश
सः पुराण पुरुषोत्तमः जानके वल्लभः श्रीमान् प्रमेय पराक्रमः इत्येतानि जपन् नित्यं मद्भक्तः श्रद्धयान्वितः अश्वमेधादिकं पुण्यं सम्प्राप्नोति न संशयः रामं दूरबादलश्यामं पद्माक्षं वेदवाशस स्तुवन्ते नाम वेदिभ्येन ते संसारिणो नराः रामं लक्ष्मणमूर्धजं रघुवरं शेनापतिं सुन्दरम् काकुत्स्थं करुणार्णवं गुणनिधिं विप्रप्रियं धार्मिकम् राजेन्द्रं सत्यसन्धं दशरथतनयं श्यामलं शान्तमूर्तिं वन्दे लोकाभिरामं रघुकुलं राघवं रावणारें रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीताय पतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम वरदाग्रज राम राम श्रीराम राम रणकर्कश राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्र चरणौ मनसा स्मरामि श्रीरामचन्द्र चरणौ वचसा गृह्णामि श्रीरामचन्द्र चरणौ शिरसा नमामि श्रीरामचन्द्र चरणौ शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालो नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे च जनकात्मजा पुरतो मारुतिर्यस्य तं वन्दे रघुनन्दनम् लोकाभिरामं रणरङ्गधीरं राजीवनेत्रं रघुवंशनाथम् कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठम् वातात्मजं वानरयोधमुख्यं श्रीरामदूतं शरणं प्रपद्ये कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलाम् आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम् भर्जनं भवभीतानामर्चनं सुखसम्पदाम् तर्जनं यमदूतानां राम रामेति गर्जनम् रामो राजमणिः सदा विजयते रामं रमेशं भजे रामेणाविहता निशाचरचमो रामाय तस्मै नमः रामान्नास्य परायणं परतरं रामस्य दासोऽम्यहम् रामे चित्तलयः सदा भवतु मे भो राम मामुत्तर राम रामेति रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने आपदामपहर्तारं दातारं सर्वसम्पदां